रत्नोषिकमीड्यो अध्वरेषु सनाच्चहोदानं जष्टसत्से स्वाञ्जाग्ने तनुवं विप्रजस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्दुष्टमयुतो अनुषिक्तं देवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दुर्वादुस्वप्ननाशनी काण्डात् काण्डरोहन्ति परुषः परे एवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे गौरीमिमाजसलिलानि तक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदी नवपदे बभूवुषि सहस्राक्षरा परमे व्योमन् ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहि कन्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो अस्मग्नये नमः पृथिव्यै नमोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 तच्छञ्जोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः।